नमस्काराः श्रोतृवृन्देभ्यः। साम्प्रतं भवन्तः शृण्वन्ति संस्कृत साप्ताहिकीति कार्यक्रमम्, यत्र वयं संस्कृत जगतः नानाविधान् ज्ञानसम्पृक्तान् हर्षाभिवर्धकान् घटनाक्रमान् सूचनाश्च श्रावयामः। अहमस्मि कार्यक्रमस्य समुद्घोषकः पुनीतत्रिपाठी। मान्याः, नीतिशास्त्राणां विशालः भण्डारः अस्ति। अस्मत् संस्कृतभाषायाम् अत्र शास्त्रेषु नीतिपरकाणाम् उपदेशानां महत्तमः संग्रहः अस्ति। का तावत् नीतिः इत्युक्ते किं कर्तव्यं, कथं कर्तव्यं, कः कर्ता, कस्मै कर्तव्यं चेति विवेकपूर्ण निर्णयस्य संविधान प्रस्तुतिर्नाम नीतिः। नीतयः सुवचांसत्वेन उच्यन्ते चेत् सूक्तयः, सुभाषिताः वा कथ्यन्ते। शृणुमस्तावत् अद्यतनं सुभाषितं मधुरस्वरेण च प्रस्तौति श्री रूपलाल शर्मा। अतितृष्णा न कर्तव्या, तृष्णां नैव परित्यजेत्, शनैः शनैश्च भोक्तव्यम्, स्वयं वित्तम् उपार्जितम्। अर्थात अत्यधिक लालच नहीं करना चाहिए तथा सर्वथा लालच का परित्याग भी नहीं करना चाहिए और स्वयं अर्जित धन का उपभोग भी धीरे धीरे करना चाहिए। रूपलाल शर्मणे साधुवादाः। मित्राणि, मन्येऽहं स्मरन्ति भवन्तः। प्रसंगः इति अस्ति अग्रिमा प्रस्तुति। चलामस्तावत् नरेन्द्र दत्त सेमवालं प्रति। यः इदानीं हरिशरणाष्टकं सुमधुरध्वनिना प्रस्तौति। ध्येयं वदन्ति शिवमेव हि केचिदन्ये, शक्तिं गणेशमपरे तु दिवाकरं वै। रूपैस्तु तैरपि विभासि यतस्त्वमेव, तस्मात् त्वमेव शरणम् मम दीनबन्धो। सुमधुरं श्रावितं सेमवालेन। सामान्याः श्रोतारः, अस्मात् हरिशरणाष्टक प्रसंगानन्तरम् अधुना अग्रे सरामः, यत्र आशाप्ताहं प्रसार्यमाणाः वार्ताः प्रस्तूयन्ते। वस्तुतः आकाशवाण्याः प्राथमिकं दायित्वमपि अस्ति वार्ता प्रसारणम् एव। अस्तु, कार्यक्रमस्यास्य अंगेऽस्मिन् साप्ताहिक्यः वार्ताश्च प्रस्तौति डॉक्टर सुषमा। भारतीय सौर मिशन आदित्य L1 इति नामधेयस्य प्रक्षेपास्त्रस्य गणना आंध्र प्रदेशीय श्रीहरिकोटातः प्रारब्धा जाता। मेरी माटी मेरा देश इति अभियानान्तर्गतं गृहमन्त्रिणा नवदिल्ल्यां दिल्लीतः अमृत कलश यात्रा शुभारम्भिता। चालान प्रोत्साहन योजना मेरा बिल मेरा अधिकार चितेषु राज्येषु केन्द्र शासित प्रदेशेषु च शुभारम्भिता। ऋतु विभागेन सूचना एका प्रसारिता यत् अशेष देशे सितम्बर मासे सामान्य वर्षायाः संभावना वर्तते। विश्व प्रतिभागी नीरज चोपड़ा ज्यूरिख हीरक प्रतिस्पर्धा श्रृंखलायां पुरुषाणां जेवलिन स्पर्धायां द्वितीय स्थाने वर्तते। राष्ट्रपति द्रौपदी मुर्मू वर्या छत्तीसगढ़ राज्यस्य यात्रारता वर्तते। प्रधानमन्त्रिणा नरेन्द्र मोदिना काकरा पार परमाणु ऊर्जा संयन्त्रस्य तृतीय एकांशस्य पूर्ण क्षमतया साकं प्रारब्धे देशस्य वैज्ञानिकाः अभियान्त्रिकाश्च शुभासिताः। धन्यवादाः सुषमायै। साप्ताहिक वार्ताभ्यः पश्चात् वयं ज्ञान विज्ञान निदर्शन प्रभागं प्रस्तौमः। अद्य एतस्मिन् उपक्रमे साक्षात्कारार्थम् अस्माभिः सह अतिथित्वेन समुपस्थितोऽस्ति
आचार्यः हंसधर झा, ज्योतिष विभागाध्यक्षः, केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्थः। भवता सह संवादं च विधास्यति निधि झा। नमो नमः। अयि ज्ञानवयोवृद्धाः सुधीयः श्रोतारः, ज्ञानविज्ञान निदर्शनीति अन्वर्थ संज्ञके प्रभागे भवतां भवतीनां च स्वागतं व्याहरामि अहं निधि झा। इह प्रभागे कश्चित् महाजनः पण्डितप्रवरः मनीषी स्वानुभवात्मकैः समुपदेशैः अस्माकं पथ प्रदर्शनमाचरति इति प्रसिद्धमेव। कार्यक्रमस्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे आकाशवाण्यां संवादाय अद्य अस्माभिः सह विराजन्ते केन्द्रीय संस्कृत विश्वविद्यालये भोपाल परिसरस्य ज्योतिष विभागाध्यक्षाः प्रोफेसर हंसधर झा महाभागाः। झा महाभागानां प्रणति पूर्वकं स्वागतम् अभिनन्दनं च व्याहरामि। धन्यवादः। मान्याः, साक्षात्कार प्रभागस्य प्रथमे अंशे प्रश्नः अस्ति यत् ग्रह नक्षत्राणां ज्योतिषेन कीदृशः सम्बन्धः अस्ति? हरि ओम्। इदानीं ग्रहनक्षत्राभ्यां ज्योतिषस्य कीदृशः सम्बन्धः अस्ति इति विषये किमपि वक्तुमिच्छामि। तत्र जानाति भवति यत् ज्योतिषशब्दः स्वयमेव ग्रहनक्षत्रवाचकः अस्ति इति मन्ये। वस्तुतः ज्योतिषां ग्रहनक्षत्रादीनां गति स्थित्यादिकम् अधिकृत्य कृतं शास्त्रं ज्योतिषं कथ्यते। अर्थात् आकाशे नभोमण्डले यानि ग्रहनक्षत्राणि ज्योतिर्मयानि अवलोक्यन्ते तेषां ग्रहनक्षत्राणां गतिस्थित्यादिकम् आधारीकृत्य शास्त्रमिदं प्रवर्तते। तत्र खगोलशास्त्रमपि कथ्यते ज्योतिषशास्त्रं, यतः खगोलीय पदार्थानां चिन्तनं विद्यते। अत्र खगोलीय पदार्थानां गतिस्थित्यादि जन्यं ज्ञानं, तत्सम्बन्ध प्रभावः इत्यादिकं सर्वं तत्र विवेचितमस्ति ज्योतिषशास्त्रे। जानाति भवति यत् खगोले अनन्तानि पिण्डानि सन्ति, किन्तु तेषु कानिचन पिण्डानि चलानि तथा शेषाणि अचलानि सन्ति। तत्र यानि अचलानि पिण्डानि तानि एव नक्षत्रपदवाचकानि सन्ति। महर्षि पराशरेण कथितं यत् न क्षरन्तीति निश्चलाः, ते पदार्थाः न क्षरन्ति इति नक्षत्रम्। अर्थात् नभोमण्डले ते स्थिराः सन्ति। ये यत्र सन्ति बिम्बात्मकाः पदार्थाः ते तत्रैव भवन्ति सर्वदैव। अतएव तानि स्थिराणि नक्षत्राणि कथ्यन्ते। तथा ये विपुलाकारवन्तः पदार्थाः बिम्बाः सन्ति ते गतिमन्तः, ये गतिमन्तः सन्ति ते ग्रहाः कथ्यन्ते। यतः ते नक्षत्राणि गृह्णन्ति, अतः ते ग्रहाः कथिताः अस्माकं ऋषिप्रवरैः। एवं तेषां ग्रहाणां यतो हि अत्र खलु पृथिव्यां प्रभावः आपतति इति कृत्वा तेषां प्रभावाणां चिन्तनं वैज्ञानिकं विश्लेषणम् अस्माकं ऋषिप्रवरैः अनुसन्धाय लिखितम् अत्र ज्योतिषशास्त्रे। अतएव ज्योतिषशास्त्रस्य महत्त्वम् अत्र खलु भुवि सर्वत्र विद्यते। अतः तेषां ग्रहाणां प्रभावजन्यं ज्ञानं यत् विराजते अत्र शास्त्रे तत् अत्यन्तम् उपयोगि विद्यते भवति सर्वेषां कृते। एतदेव नहि कालविधायकं शास्त्रमपि कथ्यते इदं, यतः कालजन्यं ज्ञानम् अत्रैव ज्योतिषशास्त्रे विहितं वर्तते। बहु समीचीनम्। झा महाभागाः, ज्योतिषं कालशास्त्रमपि कथं कथ्यते? ज्योतिषं कालशास्त्रमपि कथ्यते, यतः ग्रहाधीनं जगत् सर्वं, समस्तं जगत् ग्रहाधीनम् अस्ति इति अस्माकं ऋषीणां मतं। तत्र ग्रहेषु रविचन्द्रौ अत्यन्तं प्रमुखो वर्तेते। तत्रापि सूर्यस्य अत्यन्तं महत्त्वं वर्तते। वस्तुतः सूर्य एव कालनियामकः, अर्थात् सूर्यगत्या एव कालस्य ज्ञानं कर्तुं शक्यते। यतः यथा मासज्ञानं, वर्षज्ञानं, ऋतुज्ञानं सर्वमपि सूर्यगत्याधारितं विद्यते। अत्र सूर्यस्य एक अंश भोगकालः सौरदिनम् एकं कथ्यते, तथा 30 अंश भोगकालः
अर्थात एक राशि भोग कालः सौरः मासः भवति तथा 12 राशि भोग कालः सौरं वर्षं भवति। तत्र ऋतूनाम् अपि ज्ञानं सूर्यगत्याधारितम् एव विद्यते यतः मासद्वयात्मकः ऋतुः भवति। अतएव कालस्य समग्रतया नियामकः सूर्यः विद्यते। अतः सूर्यगत्याधारितं शास्त्रमिदं कालशास्त्रं कथ्यते। तत्र चन्द्रः अपि तथैव सहयोगी विद्यते यतः तिथ्यादि ज्ञानं यदस्ति तत् चन्द्रगत्या रविचन्द्रगत्याधारितं विद्यते। अर्थात रविचन्द्रयोः यदा गत्यन्तरं 12 अंशात्मकं जायते तदा एका तिथि भवति तथा 30 तिथीनाम् एकः चान्द्रमासः भवति। एवं 12 चान्द्रमासानां चान्द्रवर्षं भवति। मान्याः प्रभागस्य अन्तिमे चरणे वयं ज्ञातुमिच्छामः यत् अद्यत्वे ज्योतिषशास्त्रस्य का उपादेयता वर्तते। अद्यत्वे एव नहीं पुराकालतः एव ज्योतिषशास्त्रस्य महत्त्वं विद्यते। इदानीमपि अत्यन्तं ज्योतिषशास्त्रस्य महत्त्वम् उपयोगिता वा अस्त्येव तथैव। यतः वर्षमासादिज्ञानं ऋतुज्ञानं ज्योतिषशास्त्रं विना कुत्रापि न भवितुमर्हति। यतः सूर्य चंद्र गत्याधारितं शास्त्रविदं तथा कालः सूर्य चंद्र गत्याधारितः एव। तस्य प्रभावः अपि अत्यन्तं महत्वपूर्णः अवलोकितः अस्माकं ऋषिप्रवरैः। अत्र पृथिव्यां ग्रहनक्षत्रादीनां प्रभावः प्रतिक्षणं पतति। किंवा सम्पूर्णं ब्रह्माण्डम् एकेन पदार्थेन अपरः पदार्थः सम्बन्धितः अस्ति। अतएव समेषां ग्रहाणां नक्षत्राणां च प्रभावः अत्र पृथिव्यां पतति। वस्तुतः पंचांग रचना भवति अस्माकं ज्योतिषशास्त्रे तत् अत्यन्तं लोकोपयोगी भवति। तत्र तिथि नक्षत्रवार योग करण ज्ञानं तथा पर्वादि ज्ञानं सर्वमपि तत्र पंचांगे भवति। पंचांगस्य रचना ज्योतिषशास्त्र ज्ञानमन्त्रा न भवितुमर्हति। अतएव अत्यन्तम् उपयोगी शास्त्रं विद्यते। एवं फलित शास्त्रमपि कथ्यते। अत्र ग्रहाणां प्रभावम् अधिकृत्य तत्र अस्माकं ऋषिप्रवरैः शास्त्रमिदं रचितं। तस्य प्रत्यक्षानुभूतिः अस्माभिः क्रियते इदानीमपि प्राचीनकालतः अपि। अतः एव अत्यन्तं शास्त्रविदं लोकोपयोगी सर्वैरपि अस्माकं भारतीयैः किंवा समग्रेपि विश्वे अस्य ज्योतिषशास्त्रस्य महत्त्वं दरीदृश्यते। पठन्ति जनाः अस्माकं विश्वविद्यालये अपि अत्र ज्योतिषशास्त्रस्य अध्ययनं भवति, खगोलशास्त्रस्य अध्ययनं भवति तथा तत्र शोधकार्यमपि अस्माकं विश्वविद्यालये अस्मिन् विषये विधीयते। नैके छात्राः शोधकार्यं कुर्वन्तः सन्ति, कृतवन्तः। अतएव शास्त्रविदम् अत्यन्तं महत्वपूर्णं लोकोपयोगी च। विद्वद्वाणीम् अवधार्य आनन्दिताः स्मः। विदुषे स्वामूल्य समय प्रदानाय साधुवादाः। धन्यवादः। जयतु संस्कृतं, जयतु भारतं। सर्वेभ्यो नमो नमः। आभार भार भरिता स्मः वयं श्रीमन्तं झा महोदयं प्रति धन्यवादाश्च निधये। माननीयाः श्रोतारः, असंसारं संस्कृतभाषायाः अध्येतारः समुपासकाः प्रेमिणश्च वाक्यं विशिष्टं व्यहरन्तः सन्ति इति ज्ञातुं चलामः पुरुषोत्तम सर्मणं प्रति। यो हि संस्कृत दिग्दर्शनस्य अस्मिन् चरणे संस्कृत जगतः विशिष्टाः वार्ताः संकलय्य प्रस्तौति। अन्ताराष्ट्रिय संस्कृत दिवसम् अवलम्ब्य जगति सर्वत्र संस्कृत सप्ताहस्य आचरणं विधीयते। ऐषमः संस्कृत सप्ताहः सोमवासरात् आरब्धः। रविवासरे सितम्बर मासस्य तृतीये दिने संस्कृत सप्ताहस्य पूर्तिः भविष्यति। दिल्ली विश्वविद्यालयस्य संस्कृत विभागेन संस्कृत भारत्याः च संयुक्तरूपेण संस्कृत दिवस समारोहे शुक्रवासरे विशिष्टं व्याख्यानं संस्कृत विज्ञान प्रदर्शनी च आयोज्येते। अत्रावसरे संस्कृत संस्कृत्योः पारसीक भाषायाश्च अंतरसंबंध विषये व्याख्यानम् अभवत्।
केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रयागराजस्थितः गंगानादझा परिसरः 15 दिवसीयां संस्कृत भाषा शिक्षण कार्यशालाम् आयोजयति। एषा कार्यशाला प्रतिदिनं सायं 4:15 सार्ध-5 यावत् भवति। कार्यशालायाः सम्पूर्तिः सितम्बर मासस्य 12 दिने भविष्यति। विगते शनिवासरे केन्द्रीय संस्कृत विश्वविद्यालयेन देववाणी परिषदा PGDAV सांज्य महाविद्यालयस्य संस्कृत विभागेन च नवदिल्ल्यां राष्ट्रिया संगोष्ठी समायोजिता। अस्यां संगोष्ठ्यां संस्कृत साहित्ये पद्मश्री रमाकान्त शुक्लस्य अवदानमिति विषये चर्चा अभवत्। मित्राणि, भारतीय ज्ञान परम्परायां पुरा मनोरञ्जनेन सह बालानां जिज्ञासाभिवर्धनाय प्रयुञ्जन्ते स्म प्रहेलिकाः। सम्प्रत्यपि परम्परेयं नानानामभिः सह परिपाल्यते एव। अस्तु, शृण्मः अद्य कां प्रहेलिकां पृच्छति डॉक्टर साधना। बालाः कथं सन्ति? अद्य अहम् एकां प्रहेलिकां स्वीकृत्य भवतां समक्षे उपस्थिता अस्मि। प्रहेलिका वर्तते, वदतु तादृशं वस्तु जागृते तत् तिष्ठति, निद्रायां च पतति। पुनः वदामि, वदतु तादृशं वस्तु जागृते तत् तिष्ठति, निद्रायां च पतति। सम्यक् उत्तरम् अस्ति नेत्रपलकम् अर्थात् पक्ष्म। प्रहेलिकायां मग्नाः श्रोतृवृन्दाः, भारतस्य वैविध्यमेव अस्ति भारतस्य वैशिष्ट्यम्। एतासु एव विशेषतासु भाषागतापि अस्ति एका अन्यतमा विशिष्टता। नानाभाषाभाषिणः सन्तोऽपि वयं स्मः एकात्मभूताः भारतीयाः। इदानीम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं प्रति चलामः, यत्र मुदिता वेतालः स्वविचारम् उपस्थापयति। प्रथमं वाक्यमस्ति, अगस्त मासस्य 29 राष्ट्रीय क्रीडा दिवसः आमान्यते। पहला वाक्य है, 29 अगस्त को राष्ट्रीय क्रीडा दिवस मनाया जाता है। मैथिली में 29 अगस्त के राष्ट्रीय क्रीडा दिवस मनायल जायत अछि। द्वितीयं वाक्यमस्ति, पंचोत्तर 19शततमे वर्षे अगस्त मासस्य 29 मेजर ध्यानचंदः जन्म अलभत। दूसरा वाक्य है, इस दिन सन 1905 में मेजर ध्यानचंद का जन्म हुआ। मैथिली में यही दिन सन 1905 में मेजर ध्यानचंद का जन्म भेलनि। तृतीयं वाक्यमस्ति, मेजर ध्यानचंदः हॉकी क्रीडायाः साधक नाम्ना ज्ञायते। तीसरा वाक्य है, मेजर ध्यानचंद को हॉकी का जादूगर नाम से जाना जाता है। मैथिली में मेजर ध्यानचंद के हॉकी का जादूगर कहल जायत छनि। चतुर्थं वाक्यमस्ति, सद्यैव भारत प्रशासनेन राष्ट्रीय क्रीडा पुरस्कारः मेजर ध्यानचंदस्य नाम्ना परिवर्तितः। चौथा वाक्य है, हाल ही में भारत सरकार ने राष्ट्रीय खेल पुरस्कार को मेजर ध्यानचंद के नाम से जोड़ा है। मैथिली में हाल ही में भारत सरकार राष्ट्रीय खेल पुरस्कार के मेजर ध्यानचंद का नाम से जोड़ी देलक। धन्यवादाः। श्रोतारः, कार्यक्रम विषये भवतां भवतीनां च प्रतिक्रियाः अस्मान् सुतरां सम्प्रेरयन्ति। सततं भवन्तः भूरि सन्देशान् सम्प्रेषयन्तु इति कामयामहे वयम्। संस्कृत साप्ताहिकीति विषये निज विचारान् ईमेल माध्यमेन सम्प्रेषयितुं निवेद्यन्ते भवन्तः। अस्माकं ईमेल संकेतोऽस्ति sanskritsaaptahiki@gmail.com। इदानीम् अत्रैवावसानं संघोषयामः। अग्रिमे सप्ताहे अभिनवाङ्कम् एकम् आदाय पुनरागमिष्यामः। तावदस्तु नमनं भवतु च समेषां शुभं मङ्गलम्।